नमो नमः। मम नाम सुरभि वानखेडे। मम विषय कुङ्कुमस्य अवमानः मानवानां विनाशः। मञ्चे विराजमानः मान्यवराः सर्वे शिक्षकाः छात्राः च नमो नमः। कुङ्कुमस्य अवमानः मानवानां विनाशः एषा उक्तिः न केवलं दार्शनिकम् अपि तु सामाजिकदृष्ट्या अपि अत्यन्तं सारगर्भा अस्ति। कुङ्कुमं नाम रक्तवर्णीयः कश्चन पदार्थः। एषः पदार्थः भारतीयसंस्कृतेः एकं पवित्रं चिह्नम् अस्ति। कुङ्कुमं सामान्यतया हल्दी इत्यस्य च भवति। हल्दी चूर्णित्वा निर्मीयते। कदाचित् कुङ्कुमरसायनानि योज्यन्ते। गृहाणां प्रवेशे, विवाहे, शृङ्गाराय, पूजायां च कुङ्कुमम् आवश्यकतया प्रयुज्यते। एषः रक्तवर्णः धूलिः शुभत्वस्य, सौभाग्यस्य, श्रद्धायाः च प्रतीकं वर्तते। नारीणां ललाटे यत् कुङ्कुमं लिप्यते तत् तस्याः सन्मानस्य सूचकं भवति। इदं सौभाग्यस्य, सुवासस्य च प्रतीकमस्ति। कुङ्कुमं देवानां पूजनेषु, विशेषतः देव्याः पूजनेषु अर्पयति। देवीपूजनेषु कुङ्कुमेन तिलकः क्रियते। विवाहेषु कुङ्कुमं वधूः वरस्य ललाटे धारयति। कुङ्कुमम् उत्सवसु, पर्वसु च महत्त्वपूर्णं भवति। कुङ्कुमं भारतीयसंस्कृतौ महत्त्वपूर्णं स्थानं भजते। कुङ्कुमं संस्कृतसाहित्ये, विशेषतः धर्मशास्त्रेषु, काव्येषु च बहुधा उल्लिखितम् अस्ति। कुङ्कुमस्य उपयोगः भारतीयसंस्कृतौ चिरकालतः प्रचलितः अस्ति। कुङ्कुमं भारतीयसंस्कृतौ एकं महत्त्वपूर्णं तत्त्वम् अस्ति। किन्तु अधुना काले परम्परायाः मूल्यस्य च अपहासः दृश्यते। लोकाः कुङ्कुमम् एकं मॉडर्न् नवे इति त्यजन्ति, परन्तु यदा कुङ्कुमस्य अपमानः क्रियते तदा एषः अपमानः न केवलम् एका वस्तोः किन्तु सम्पूर्णायाः भारतीयसंस्कृतेः अपि अपमानः भवति। अस्मिन् प्रसङ्गे एकम् उदाहरणं चिन्तयामः। यदा एका वृक्षस्य मूले उपेक्षा क्रियते तदा सः वृक्षे शनैः म्रियते। तथैव यदा संस्कृतेः मूले कुङ्कुमवत् प्रतीकानि अपेक्षितानि भवन्ति तदा समाजस्य पतनम् अपरिहार्यम्। कुङ्कुमस्य अवमानः आत्मसन्मानस्य ह्रासः अस्ति। संस्कृतिरपि शरीरवत् अस्ति। यदा कश्चन अङ्गः नष्टः भवति तदा सर्वशरीरं बाध्यते। कुङ्कुमं केवलं पूजायाम् उपयोगी इति न, किन्तु अस्य दर्शनम् अपि शान्तिं, भक्तिं, सत्त्वं च जनयति। यदा बालकाः बालिकाः च बाल्ये कुङ्कुमस्य अर्थं न जानन्ति तदा संस्कृतेः उत्तरभारं तेषां हस्ते न स्थापयितुं शक्यते। अतः अस्माभिः कार्यं करणीयं। कुङ्कुमस्य महत्त्वं बाल्ये एव शिक्षयामः। विद्यालयेषु, गृहेषु च परम्पराणां मूल्यं स्थिरीकरोतु। अस्मिन् अधुना काले अपि कुङ्कुमस्य रक्षणाय, धर्मस्य स्थापनाय च अनेकाः वीराः स्वप्राणान् अर्पयन्ति। ऑपरेशन सिन्दूर इति नाम्ना कुपवाडाप्रदेशे भारतीयसेनया दत्तं बलिदानम् अस्माकम् आत्मगौरवस्य प्रतीकं वर्तते। ते वीराः स्वदेशस्य रक्षणाय, धर्मस्य स्थापनाय च रक्तम् उत्सृजन्ति यत् कुङ्कुमवत् शोभते। कुङ्कुमस्य सङ्कल्पः केवलं पूजायां न अस्ति, किन्तु त्यागे, शौर्ये च अपि दृश्यते। एव कुङ्कुमं परम्परा च रक्तेन रक्षिते इत्यस्मिन् सत्ये दृढं निष्ठां कुर्मः। धर्म, श्रद्धा, परम्परा एतेषां रक्षणम् एव उन्नतेः पन्थः अस्ति। उदात्तं जीवनम् इच्छामः चेत् परम्परायाः रक्षणम् आवश्यकम्। कुङ्कुमस्य सन्मानः आत्मसन्मानस्य रक्षणम् अस्ति। कुङ्कुमं रक्षामः, संस्कृतिं पालयामः, जीवनं सुशोभयामः। धन्यवादः।